श्रीशिवहृदयम् अस्य श्रीशिवहृदयस्तोत्रमहामन्त्रस्य वामदेव ऋषिः पङ्कैश्चन्दः श्रीसाम्ब सदाशिवदेवताः ॐ बीजं नमः शक्तिः शिवा कीलकम् मम चतुर्वर्गफलाप्तये श्रीसाम्ब सदाशिवहृदयमन्त्रजपे विनियोगः ऋष्यादिन्यासः वामदेव ऋषिभ्यो नमः शिरसि पङ्क्ैच्छन्दसे नमः मुखे श्रीसाम्ब सदाशिवायदेवतायै नमः हृदि ॐजायन गुह्ये नमः सक्तये नमः पादयो शिवायेति कीलकाय नमः नाभौ विनियोगाय नमः इति करसम्पुटे करन्यासहां सदाशिवाय अङ्गुष्ठाभ्यां नमः नं गङ्गाधराय तज्जनीभ्यां नमः मम मृत्युञ्जयाय मध्यमाभ्यां नमः सिंशूलपानये अनामिकाभ्यां नमः वाम् पिनाकपानये कनिष्ठिकाभ्यां नमः यं वुमापतये करतलकरपृष्ठाभ्यां नमः अङ्गन्या ॐ सदा शिवाय हृदयाय नमः नं नम गङ्गाधराय शिरसे स्वाहा मम मृत्युञ्जयाय शिखायै वषट् सिं शूलपानये कवचाय अहं वां पिनाकपानये नेत्रत्रयाय औषट् यम्बुमापतये अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्भन्दः ध्यानम् वा मां कन्यस्तवामीतरकरकमलायास्तथा वामहस्ता न्यस्तारक्तोत्पलाया सर्वा द्रुतपरसु मृगाभीष्टदः काञ्चनाभः ध्येयः पद्मासनस्तः परललितवपुः सम्पदे पार्वती सः स्तोत्रम् ॐ प्रणवो मे शिरसः पातु मायाबीजं शिखां मम प्रासादो हृदयं पातु नमो नाभिं सदावतु लिङ्गं मे शिवः पायादस्थान्नं सर्वसन्धिषु ध्रुवः पादयुगं पातु कटिं सदावतु। नमः शिवाय कण्ठं मे शिरो माया सदावतु शक्यष्टार्नः सदा पायादपादतलमस्तकं सर्वदिक्षु च वर्णव्याहृत्पञ्चार्णपापनाशनः वाग्भीजपूर्वः पञ्चार्णो वाचां सिद्धिं प्रयच्छतु लक्ष्मीं दिशतु लक्ष्यार्धः कामाद्यकाममिच्छतु परापूर्वस्तु पञ्चार्णः परलोकं प्रयच्छतु मोक्षं दिशतु ताराद्यः केवलं सर्वदावतु त्र्यक्षरीसहितः शिम्भुः त्रिदिवं सम्प्रयच्छतु सौभाग्यविद्यासहितः सौभाग्यं मे प्रयच्छतु षोडशी सम्पुटतः शम्भुः सर्वदा मां प्ररक्षतु एवं द्वादशभेदानि विद्याय सर्वदावतु सर्वमन्त्रस्वरूपश्च शिवः पायान्निरन्तरं यन्त्ररूपः शिवः पातु सर्वकालं महेश्वरः शिवस्य पीठं मां पातु गुरुपीठस्य दक्षिणे वामे गणपतिः पातु श्रीदुर्गापुरतोवतु क्षेत्रपालः पश्चिमे तु सदा पातु सरस्वती आधारशक्तिः कालाग्निरुद्रो माण्डूकसङ्गितः आदिकूर्मो कूर्मो वराहश्चानन्तः पृथिवी तथा एतान् मां पातु पीठादः सर्वत्र देवताः महार्णवे जलमये मां पायदमृतार्णवः रत्नद्वीपे च मां पातु सप्तद्वीपे स्वरः तथा तथा हिम गिरिः पातु गिरिकाननभूमिषु मां पातु नन्दनोद्यानं कोद्यानभूमिषु कल्पवृक्षः सदा पातु मम कल्पसहेतुषु भूमौ मां पातु सर्वत्र सर्वदा मणिभूतलम् गृहं मे पातु रत्ननिर्मितमण्डपम् आसने शयने चैवा रत्नसिंहासनं तथा धर्मं ज्ञानं च वैराग्यम् ऐश्वर्यं चानुगच्छतु अथा ज्ञानमवैराग्यामनैश्वर्यं च नश्यतु सत्वरजस्तमश्चैवा गुणान् रक्षन्तु सर्वदा मूलं विद्या तथाकं दो नालं पद्मं च रक्षतु पत्राणि मां सदा पातु केसरः कर्णिकावतु मण्डलेषु च मां पातु सोमसूर्याग्निमण्डलम् आत्मात्मानं सदा पातु अन्तरात्मान्तरात्मकम् पातु मां परमात्मापि ज्ञानात्मा परिरक्षतु वामा तथा श्रेष्ठा रौद्रिकाली तथैव च बलपूर्वा तथैव च बलप्रमथनी चापि सर्वभूतदमन्यथा मनोन्मनी च नवमीयेता मां पातु देवताः योगपीठः सदा पातु शिवस्य परमस्य मे श्रीशिवो मस्तकं पातु ब्रह्मरन्ध्रमुमावतु हृदयं हृदयं पातु शिरः पातु शिरो मम सिकां सिका सदा पातु कवचं कवचोवतु नेत्रत्रयं पातु अस्तौ अस्त्रं च रक्षतु ललाटं पातु हृल्लेखा गगनं नासिकावतु प्राकागण्डयुगं पातु वोष्टौ पातु करालिकः जिह्वा पातु महेश्वासौ तालु तालुमूलं तु सावित्री जिह्वामूलं सरस्वती वृषध्वजः पातु कण्ठं क्षेत्रपालो भुजौ मम चण्डीश्वरः पातु वक्षो दुर्गाकुक्षिं सदा वतु स्कन्दो नाभिं सदा पातु नन्दी पातु कटिद्वयं पार्श्व विघ्नेश्वरः पातु पातु सेनापतिर्वलिम् ब्राह्मीलिङ्गं सदा पायादसिताङ्गादिभैरवाः रुरुभैरवयुक्ता चागुदम्पायान्महेश्वरः चण्डयुक्ता च चा कौमारी चोरुयुग्मं च रक्षतु वैष्णवीक्रोधसंयुक्ता जानुयुग्मं स उन्मत्तयुक्ता वाराहि जङ्घायुग्मं प्ररक्षतु कपालयुक्ता माहेन्द्री गुल्फौ मे परिरक्षतु चामुण्डाभीषणयुता पादपृष्ठे सदावतु युता लक्ष्मी रक्षेत्पादतले उभे पृथगष्टौ मातरस्तु नखान् रक्षन्तु सर्वदा रक्षन्तु रोमकूपानि असिताङ्गादिभैरवाः वज्रहस्तच्छ मां पायादिन्द्रः पूर्वे च सर्वदा आग्नेयां दिशि मां पातु शक्तिहस्तो न लो महान् दण्डहस्तो यमः पातु दक्षिणा दिशि सर्वदा निरृतिः खड्गहस्त नैरृत्यां दिशि रक्षतु प्रतीक्ष्यां वरुणः पातु पाशहस्त मां सदा वायव्यां दिशि मां पातु ध्वजहस्तः सदा गतिः उदीच्यां तु कुबेरस्तु गदाहस्तः प्रतापवान् शूलपानि शिवाः पायात् ईशान्यां दिशि मां सदा कमण्डलुधरो ब्रह्मा ऊर्ध्वं मां परिरक्षतु अधस्ताद्विष्णुरव्यक्तश्चक्रपाणि सदावतु, ं ह्रौं ईशानो मे शिरः पायात् ॐ ह्रैं मुखं तत्पुरुषोऽवतु ॐ ह्रूं अघोरो हृदयं पातु ॐ ह्रीं वामदेवस्तु गुह्यकम् ॐ ह्रां सद्यो जातस्तु मे पादौ ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः पातु मे शिखा फलश्रुतिः अनुक्तमपि यत् स्नानं तत्सर्वं सर्वं इतिमे इति मे कथितं नन्दिन् शिवस्य हृदयं परम् मन्त्रयन्त्रस्तदेवानां रक्षणात्मकमद्भुतम् सहस्रावर्तनात् सिद्धिं प्राप्नुयान् प्राप्नुयान्मन्त्रवित्तमः शिवस्य हृदयेनैवा नित्यं सप्ताभिमन्त्रितं तोयं पीत्वेप्सितां सिद्धिं मण्डला मण्डलाल्लभते नरः वन्द्यापुत्रवती भूयात् रोगात् विमुच्यते चन्द्रसूर्यग्रहेणध्याम्नाभिमात्रोदके स्थितः मोक्षान्तं प्रजेपेद्भक्त्या सर्वसिद्धिस्वरो भवेत् रुद्रसंख्या जपाद्रोगी जा नीरोगी जायतोक्षणात् उपोषितः प्रदोषे च श्रावण्यां सोमवासरे शिवं सम्पूज्य यत्नेनाहृदयं तत्परो जपेत् कृत्रिमेषु च रोगेषु वातपित्तज्वरेषु च त्रिसप्तमन्त्रितं तोयं पीत्वारोग्यमवाप्नुयात् नित्यमष्टोत्तरशतं शिवस्य हृदयं जपेत् मण्डलाल्लभते नन्दीं सिद्धिदं नात्र संशयः किं बहुक्तेन नन्दी सा शिवस्य हृदयस्य च जपित्वा तु महेशस्यावाहनत्वमवाप्स्यसि इति श्रीलिङ्गपुराणे उत्तरभागे वामदेवनन्दीश्वरसंवादे शिवहृदयस्तोत्रनिरूपणं नाम अष्टषष्टितमोऽध्यायः समाप्तः